पुनरीकाक्ष्यं सर्वपापं सर्वोदेव नमः। ओम कर्म पुत्रो सम्प्रति कुरुक्षेत्रे गंगागया प्रभात पुष्पराणि च एतानि च पुण्यतीर्थानि सर्वपापमः तत्र महालक्ष्मी नमस्तु तत्र पुष्पमाल्यं समर्पयामि। पापं सर्वो देव नमः। ओम इदं गजवन्दाय पापं सर्वपापं नमः। तत्र सर्वपापं नमः। इदं सर्वतन कर्म शोभारम्भे स्वमस्तु तत्र क्षतं प्रति दीप धरिକି ଠିଆ ହୁଅନ୍ତୁ। सर्वं समाप्ते दीपं ज्योति धनार्दनम् आग्राहं परमारते सर्वगणाय दीपं समर्पयामि। ओम इदं सर्वपापं नमः। ओम दीप कर्मसाक्षी यावत् सर्वं समाप्ते दीपं ज्योति धनार्दनम् आग्राहं परमारते सर्वगणाय दीपं समर्पयामि। पापं सर्वो देवो नमः। तत्र दीपयो पुष्पमल्यो समर्पयामि। श्री भगवन्तो ओम इदं सर्वो देवो नमः। ओम इदं हिरण्यगर्भाय विद्यपापं सर्वभूतानां कर्मे शुभारम्भे स्वमस्तु तद दीपयं पुष्पमाल्यं समर्पयामि। इदं सर्वपापं पाणिपादार्घ सम्भूते विद्यपापं सर्वो देवो नमः। इदं दीपयं पुष्पमाल्यं समर्पयामि। दीपं ज्योति धनार्दनम् आग्रहं प्रवारते सर्वपापं दीपयं समर्पयामि। सर्वो देवो नमः। ओम गणानां तु गणपति होवामहे बुधेनं बुधिपति हवामहे। ओम भगवतः पुत्रो तिष्ठः सर्वपापं सर्वो देवो नमः। ओम सर्वपापं सर्वो क्षतं प्रति कुरुक्षेत्रे गंगाया प्रभात पुष्पराणि च एतानि।